श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लब्धविभ्रमायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 12 देवी। ओं नमः चण्डिकायै राजोवाच वद यज्ञविधिं सम्यक् देव्यास्तस्याः समन्ततः श्रुत्वा करोम्यहं स्वामिन् यथाशक्ति ह्यतन्द्रितः पूजाविधिं च मन्त्रां च होमद्रव्यमसंशयत् ब्राह्मणाः कतिसंख्याश्च दक्षिणाश्च तथा पुनः व्यासोवाच शृणु राजन् प्रवक्ष्यामि देव्या यज्ञं विधानतः द्रविदं तु सदा ज्ञेयं विधिदृष्टेन कर्मणा सात्विकं राजसं चैव तामसं च यथा तथा परं मुनीनां सात्विकं प्रोक्तं नृपाणां राजसं स्मृतम् तामसं राक्षसानां वै ज्ञानिनां तु गुणोज्जितं विमुक्तानां ज्ञानमयं विस्तरात् ब्रवीमि ते देशकालस्तथा द्रव्यं मन्त्राश्च ब्राह्मणात् तथा श्रद्धा च सात्विकी यत्र तं यज्ञं सात्विकं विदुः द्रव्यशुद्धिः क्रियाशुद्धिः मन्त्रशुद्धिः च भूमिप भवेत्यदि तदा पूर्णं बलं भवति नान्यथा अन्योपार्जितेनैव द्रव्येण सुकृतं कृतं न तिरिह लोके च परलोके न तत्फलं तस्मान्न्यायार्जितेनैव कर्तव्यं सुकृतं सदा यशसे परलोकाय भवेतेव सुखाय च प्रत्यक्षं तव राजेन्द्र पाण्डवै यत्र साक्षाद्धरि कृष्णो यादवेन्द्रो महामनाः ब्राह्मणः पूर्णविद्याश्च भारद्वाजादयस्तथा कृत्वा यज्ञं सुसम्पूर्णं मासमात्रेण पाण्डवैः प्राप्तं महत्तरं कष्टं वनवासश्च दारुणः पीडनं चैव पाञ्चाल्याः तथा द्यूते पराजयः वनवासो महत्कष्टं गतं मकजं बलं दासद्वञ्च विराटस्य कृतं सर्वैः महात्मभिः कीचकेन परिक्लिष्टा द्रौपदी च प्रमद्वारा आशीर्वादाद्विजातीनां क्व गता शुद्धसे चेतसां भक्तिर्वा वासुदेवस्य क्व गता तत्र संकटे न रक्षिता तदा किमित्र चिन्तनीयं वै धर्मवैगुण्यकारणं केशवे सति देवेश धर्मपुत्रे युधिष्ठिरे भवितव्यमिति प्रोक्ते निष्फलं स्यात् तदागमः वेदमन्त्राः तथान्ये च विदतासुरसंशयं साधनं निष्फलं सर्वमुपायश्च निरर्थकः भवितव्यं भवत्येव वचने प्रतिपादके आगमोऽभ्यर्थ वादः स्यात्क्रिया सर्वा निरर्थकाः स्वर्गात्तञ्च तपो व्यर्थं वर्णधर्मञ्च वै तथा सर्वं प्रमाणं व्यर्थं स्यात् भवितव्ये कृते कृते उपयञ्चाभिमन्तव्यं दैवं सोपाय एव च कृते कर्मणि चेत् सिद्धिः विपरीता यदा तत्कर्म बहुधा प्रोक्तं विद्वद्भिः कर्मकारिभिः कर्तृभेदान् मन्त्रभेदात् द्रव्यभेदात् तथा पुनः यथा मघवता पूर्वं विश्वरूपो वृतो गुरुः विपरीतं कृतं तेन कर्म मातृहिताय वै देवेभ्यो दानवेभ्यस्तु स्वस्तिद्युक्त्वा पुनः पुनः असुरा मातृपक्षीयाः कृतं देशाञ्चरणं दैत्यान् धृत्वादिसम्पुष्टां चुकोपमघवा तथा शिरांसि तस्य वज्रेण चिच्छेदतरसा हरिः क्रिया वैगुण्यमत्रैव कर्तृभेदादसंशयं नो चेत् पञ्चालराजेन रोषेणापि कृता क्रिया भारद्वाजविनाशाय पुरा दशरथेनापि पुत्रेष्टिस्तु कृता यदा पुत्रस्य सुतास्तस्य चत्वारः सम्प्रजज्ञे
यज्ञिरे अत क्रियाकृता युक्त्वा सिद्धिदा सर्वथा भवेत् अयुक्ता विपरीता स्यात् सर्वथा नृपसत्तम पाण्डवानां यथा यज्ञे किञ्चिद्वैगुण्ययोगतः विपरीतं फलं प्राप्तं निर्जितास्ते दुरोदरे सत्यवादी तथा राजन् धर्मपुत्रो युधिष्ठिरः द्रौपदी च तथा साध्वी तथान्येऽप्यनुजा शुभाः कुद्रव्ययोगाद्वैगुण्यं समुत्पन्नं मकेत्तवा साभिमानैः कृताद्वाभिः सात्विकं भोजनं ये वै नित्यं कुर्वन्ति तापसाः न्यायार्जितं च वन्यं च तथा ऋष्यं सुसंस्कृतं पुरोडाशपरा नित्यं वियुवा मन्त्रपूर्वकाः श्रद्धाधिका मकाराजन् सात्विका परमास्मृताः राजसा द्रव्यबहुलाः सयूपाश्च सुसंस्कृताः क्षत्रियाणां विशाञ्चैव साभिमानञ्च वै मकाः तामसा दानवानां वै सक्रोधा मदवर्तकाः सामर्षा संस्कृता क्रूरा महाप्रोक्ता महात्मभिः मुनीनां मोक्षमाकामानां विरक्तानां महात्मनां मानसस्तु स्मृतो यागः सर्वसाधनसंयुतः अन्येषु सर्व देशकालपृथग्द्रव्यसाधनैः सकलैस्तथा नान्यो भवति पूर्णो वै तथा भवति मानसः प्रथमं तु मनं शोध्यं कर्तव्यं गुणवर्जितं शुद्धे मनसि देहो वै शुद्ध एव न संशयः इन्द्रियार्थपरित्यक्तं यदा जातं मनःशुचि तदा तस्य मकस्यासौ प्रभवेदधिकारवान् तदासौ मण्डपं कृत्वा बहुयोजनविस्तृतं स्तम्भैश्च विपुलैश्लक्ष्णैः यज्ञियद्रुमसम्भवैः वेदीं च विशदां तत्र मनसा परिकल्पयेत् अग्नयोऽपि तथा उद्घाता प्रतिहर्ता च सभ्याश्च चान्ये यथा विधि पूजनीय प्रयत्नेन मनसैव द्विजोत्तमाः प्राणोपान तथा व्यानः सामानो दान एव च पावका पञ्च एवैते स्थाप्या वेद्यां विधानतः गार्हपत्यस्तदा प्राणोपान चाहवनीयकः दक्षिणाग्निस्तथा व्यानः समानश्चावसत्यकः सम्बोधान स्मृताह्येते पावका परमोत्कटाः द्रव्यं च मनसः पाव्यं निर्गुणं परमं शुचि मन एव तदा होता यजमान तथैव तद्यज्ञाति देवता ब्रह्म तदुद्देशेन तद्द्रव्यं हनेत् प्राणाग्निषु द्विजः पश्चाच्चित्तं निरालम्बं कृत्वा प्राणानपि प्रभो कुण्डलीमुखमार्गेण हुनेत् ब्रह्मणि शाश्वते स्वानुभूत्या स्वयं साक्षात् स्वात्मभूतां महेश्वरीं समाधिनैव योगेन ध्यायेत् चेतस्य नाकुलः सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि यथा पश्यति भूतात्मा तथा पश्यति तां शिवां दृष्ट्वा तां ब्रह्मविद् भूयात् सच्चिदानन्दरूपिणीं तथा मायादिकं सर्वं तक्तं भवति भूमिप प्रारब्धं कर्ममात्रं तु यावद्देहं च तिष्ठति जीवन तस्मात् सर्वप्रयत्नेन ध्येया श्रीभुवनेश्वरी श्रोतव्या चैव मन्तव्या गुरुवाक्यानुसारतः राजेन्नेवं कृतो यज्ञो मोक्षदो नात्र संशयः अन्ये यज्ञा सकामास्तु प्रभवन्ति क्षयोन्मुखाः अग्निष्टोमेन विधिवत् स्वर्गकामे कामो यजेदिति वेदाकुशासनं चैतत् प्रवदन्ति मनीषिणः
क्षुणे पुण्ये मृत्युलोकं विशन्ति च यदा मति तस्मात् मानसश्रेष्ठो यज्ञोऽप्यक्षय एव सः न राज्ञा साधितुं योग्यो मकोऽसौ जयमिच्छत तामसस्तु कृतः पूर्वं सर्प देवी यज्ञं कुरुष्वाद्य विततं विधिपूर्वकं विष्णुना यकृतं पूर्वं सृष्ट्यादौ नृपसत्तम तथा त्वं कुरु राजेन्द्र विधिं ते प्रब्रवीम्यहं ब्राह्मणा सन्ति राजेन्द्र विधिज्ञा वेदवित्तमाः देवी बीजवितानज्ञा मन्त्रमार्गविचक्षणाः याजकास्ते भविष्यन्ति यजमानस्त्वमेव हि कृत्वा यज्ञं विधानेन दत्त्वा पुण्यम् अकार्जितं समुद्धर महाराज पितरं दुर्गतिं गतं विप्रावमानजं पापं दुर्घटं नरकप्रदं तथैव शापजो दोषः प्राप्तपित्रा तवा नग तथा दुर्मरणं प्राप्तं सर्पदं ईशेन बुभुज न संग्रामेण गंगायां स्नानदानातिवर्जितं मरणं ते पितुस्तत्र सौदे जातं गुरुद्वः कृपणानि च सर्वाणि नरकस्य नृपोत्तम तत्रैकं कारणं तस्य न जातं चाति दुर्लभं यत्र यत्र स्थितप्राणी ज्ञात्वा ज्ञकालं समागतं साधनानां भावेभिः ह्यवशश्चाति सङ्कटे यथा निर्वेदमायाति मनसा निर्मलेन वै पञ्चभूतात्मको देहो मम किञ्चात्र दुःखतम् पतद्वद्य यथा कामं मुक्तोऽहं निर्गुणो व्ययः नाशात्मकानि तत्त्वानि तत्र का परिदेवना ब्रह्मैव तानि सर्वाणि मुक्तानि शुभानि चेतराणि च मनुष्यदेहयोगेन सुखदुःखानुसाधनात् विमुक्तोति भयात् घोरात् तस्मात् संसारसङ्कटान् इत्येवं चिन्त्यमानस्तु स्नानदानविवर्जितः मरणं चेदवाप्नोति स मुश्चेत् जन्म दुःखतः एषा काष्ठा परा प्रोक्ता योगिनामपि दुर्लभा पिता ते नृपसाधूल श्रुत्वा शापं द्विजोदितं देहे ममत्वं कृतवान् न निर्वेदमवाप्तवान् निरागो मम देहोऽयं राज्यं निगतकण्टकं कथं जीवाम्यहं कामं मन्त्रज्ञानानयन्तु वै औषधं न स्नानं न कृतं दानं न देव्या स्मरणं कृतं न भूमौ शयनं चैव दैवं मत्वा परं तथा मग्नो मोहार्णवे घोरे मृतसौदेहिना हतः कृत्वा पापं कलेर्योगात् तापयस्यावमानजम् अवश्यमेव नरकम् एतैराचरणैर्भवेत् तस्मात् तं पितरं पापात् धर नृपोत्तम सूत उवाच इति श्रुत्वा वचस्तस्य व्यासस्यामिततेजसः साश्रुकण्ठोऽति दुःखार्तो बभूव जनमे जयः दिगिदं जीवितं मेद्य पिता मे नरके स्थितः तत्करोमि यथैवाद्य स्वर्गं याति उत्तरासुतः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे अम्बायज्ञविधि वर्णनं नाम द्वादशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।